भगसत्यराधा भगेमान्धियमुदवदल्ला भगप्रणजनयगोभिरश्वै भगप्रणभिर्नवन्दस्यामा उदेदानीं भगवन्दस्यामा उदप्रविद्व उदमध्ये अन्ना उदादितामगमन् सूर्यस्य वयं देवानागो स्यामा भग एव भगवागो अस्तु देवा तेन वयं भगवन्तस्यामा तन्वा भग सर्वयुज्यवीमे सदा भगपुर एत भवेह समध्वर योषसो नमन्त दधिग्रावे वसुचये बदाय अर्वाचीन वसुविधं भगल्नः रथमिवाश्ववाजिन आवन्तु अश्ववतेर्गोमतेर्नौषधः वीरवते सदमुच्यन्तु भद्राः घृतन्तु हन विश्वतः प्रवीणा योऽयं बालस्वस्तिभिः सदन् यो माग्ने भागिनः सन्तमता भागं सिकीर्षति अभागमग्ने तं कुरु मामग्ने भागिनं कुरु स्वाहा शतमानं भवति शतायुः पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति हरि ओम्।